ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः परवरदसर्वजनं मी वशमोनय स्वाहा ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकन्निकाय नमः दम्बोदराय नमः चिन्तामणिगणपतये नमः ॐ ॐ श्रीमात्रे नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः ॐ गं गणपतये नमः ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः ॐ कमलालश्रीमेरुचक्रमा नमः ॐ श्रीमातृ नमः ॐ नमः शिवाय ॐ सूर्यमण्डलस्थित शिवलिङ्गाय नमः शिवलिङ्गस्थित कमलाल श्रीमेरुचक्रमा नमः कमलाल श्री सपरिवारसमेता श्री ललिता परमेश्वरी देवयै नमः श्री ललिता परमेश्वरी देवयै ऊर्वस्थितः ॐ श्री मातृने नमः मंत्र नमः ఓం సామం జం ఓం శ్రౌ దోం త్రం నం ఓం నమ శివాయ వేణుదత్తాత్రేయ నమ ఓం ఐం ద్రౌ బ్రూం శ్రీం వేణుదత్తలక్ష్మీదే జై నమ సర్వకార్యసిద్ధికి సర్వకామ్యసిద్ధికి మహర్షి కలమహర్షివిరచితం ॐ ह्रीं श्रीं चिन्तामणि गणपतये नमः ॐ नमो गणेशाय ॐ ईं चिन्तामणि चिन्तितः अर्धलाभ पूरय पूरय लक्ष्मी आनय आनय नमः स्वाहा ह्रीं श्रीं यीं बीजाक्षरतिष्ठुप्छन्दः गणपतिर्देवता श्रीकपिलभगवान् ऋषिः ॐ ह्रीं श्रीं चिन्तामणिगणपतये नमः ॐ नमो गणेशाय ॐ वैं चिन्तामणि चिन्तितः अर्धलाभपूरय पूरय लक्ष्मी आनय आनय नमः स्वाहा ॐ ह्रीं श्रीं चिन्तामणिगणपतये नमः ॐ नमो गणेशाय ॐ वैं चिन्तामणि चिन्तितः अर्धलाभपूरय पूरय லட்சி ஆனாய ஆனாய நம சீம் ீம் சின்மணி கணபதை நம ஓம் நமோ கணேசா ஓம் யை சின்மணிச்சிஹாபூரய பூரயலட்சி ஆனாயன நம ச ஓம் ஹ்ரீம் ஸ்ரீம் சிந்தாமணி கணபதை நம ஓம் நமோ ஓம் சிந்தாமணி கணேசாச்சி அர்லாபூராய பூரையீன நம சீம் ீம் சின்மணி நம ஓம் நமோ ஓம் சிந்தாமணி கணேசா சிண்டமர்வம் அருதலாபூராய பூரையீன ஓம் ஹ்ரீம் ஸ்ரீம் சிந்தாமணி கணபதை நம ஓம் நமோ கணேசாய ஓம் ஹ்ரீம் யை சிண்டம்திதலாபூரையூரையனோ கணேசாச்சி அதுலாப पोरय पोरय लक्ष्मी आनय आनय नमः स्वाहा ॐ ह्रीं श्रीं चिन्तामणि गणपतये नमः ॐ नमो गणेशाय ॐ हीं चिन्तामणि चिन्तितः अर्धलाभ पूरय पूरय लक्ष्मी आनय आनय नमः स्वाहा ॐ ह्रीं श्रीं चिन्तामणि गणपतये नमः ॐ नमो गणेशाय ॐ ईं चिन्तामणि चिन्तितः अर्धलाभ पूरय पूरय னாயம்ீம்ீம்ித்தமணிப நம ஓம் நமோசா ஓபூரய பூரய் ஆனாயன நம சாஹ் சிண்டமணி கணபோஷ ஓம் வீ சிண்டம అర్ధలాభ పూరయ పూరయ లక్ష్మీ ఆనయ ఆనయ నమ స్వాహ ఓం హ్రీం శ్రీం చింతామణి ఓం నమో గణేశాయ ఓం హ్రీం చింతామణి చింతమణిచి అర్ధలాభ పూరయ పూరయ లక్ష్మీ ఆనయ నమ స్వాహ ఓం హ్రీం శ్రీం చింతామణి గణపతయ నమ ఓం నమో గణేశాయ ఓం హ్రీం చింతామణి చిమణిచి అర్ధలాభ పూరయ పూరయ లక్ష్మీ ఆనయ నమ స్వాహ ஓம் ஹ்ரீம் ஸ்ரீம் சிந்தாமணி சிண்டம நம ஓம் நமோ கணேசாய ஓம் சிந்தாமணி பூரய வீங் சிண்டம்தி அதுலாபூராய பூரையீன நம சீம் ீம் ஓம் நமோ கணேசாய ஓம் சிந்தாமணி வீம் சிண்டிச்சி அதுலாபூராய பூரையீன நம ச ஓம் சிந்தாமணி சிந்தமணி கணபய ஓம் நமோ கணேசாய ஓம் ஏம் சிந்தாமணி சிந்தாமணி லக்ஷ்மி ஓம் ஓம் நமோ கணேசாய ஓம் ஏம் சிந்தாமணி யை சின்மிச்சி அதுலாபூரய பூரய लक्ष्मी आनय आनय नमः स्वाहा ओम भ्रीम श्रीं चिंतामणि गणपतियै नमः ओम नमो गणेशाय ओम येम चिंतामणि चिंतितः अद्लाभ पूरय पूरय लक्ष्मी आनय आनय नमः स्वाहा ஓம் ஹ்ரீம் ஹ்ரீம் ஸ்ரீம் சிந்தாமணி ஓம் ஓம் நமோ கணேசாய ஸ்ரீம் சிந்தாமணி கணபாயிச்சி அர்த்த ஓம் நமோ கணேசாய ॐ यं चिन्तामणि चिन्तितः अर्धलाभपूरय पूरय पूरय लक्ष्मी आनय आनय नमः स्वाहा ॐ ह्रीं श्रीं चिन्तौ मणिगणपतये नमः ॐ नमो गणेशोय ॐ यं चिन्तामणि चिन्तितः अर्धलाभपूरय पूरय पूरय लक्ष्मी आनय आनय नमः स्वाहा चिन्तं द्वितोऽपिहगणाधिनाधं चिन्तामणिव्योर्पति विघ्ननाधं न चिन्तितार्धं लभते क्षणेन स्थान्य विघ्नानयदीक्षणेन चिन्तां द्वितोऽपिहगणाधिनधम् चिन्तामणिञोत्पतिविघ्ननाधं न चिन्तितार्धं लभते क्षणेन सानं स्थानं सायन्ति विघ्नयदीक्षणेन चिन्तां वितोऽपिह्यगणाधिनादं चिन्तामणिञ्जोत्पत्तिविघ्नाधं न चिन्तितार्धं लभते क्षणेन చింతం వితోపీహ స్థాన్య విఘ్నయదీక్షితోహాధినోదం చింతమణిజోత్పత్తి విఘ్న చిర్ధం లభతేక్షణ స్థాన్య చింతం వితోపీహ గణాధినోదం చింతమణిజోత్పత్తి విఘ్నోదం నితర్ధం లభతేక్షణ स्थान्यन्ति विघ्ना नयदीक्षणेन चिन्तान्वितो पीह गणाधिनाथं चिन्तामणिं योत्पति विघ्ननाथं न चिन्तिताधं लभते क्षणेन स्थान्यन्ति विघ्ना न यदीक्षणेन चिन्तान्वितो पीह गणाधिनादं चिन्तामणिं योत्पति विघ्ननाधं न चिन्तितार्धं लभते क्षणेन सायन्ति विघ्ना न यदीक्षणेन चिन्तां वितोऽपिह प्रणाधिनाथं चिन्तामणिं योत्पति विघ्ननाधं न चिन्तितार्धं लभति क्षणेन स्तान्यंते विघ्रां नयदि इच्छनीना चिंतांवितोपे हगनो धिनो धम् चिंतामन योपति विघ्रां धम् नचिंतिता धम लब्धि इच्छनीना स्तान्यंते विघ्रां नयदि इच्छनीना चिंता मनी जोर पति विघ्नाधम न चिंतिता धम लब्धि छनीना स्थान्यंति विघ्नाय अधि छनीना चिंतां वितु पीहगनाधिना विघ्नाधम न चिंतिता वाधम लब्धि स्थान्यंति विघ्नाय अधि छनीना श्रीं ह्रीं श्रीं चिन्तामणिगणपतये वाञ्छितार्धं पूरय पूरय लक्ष्मीदायक अर्धं वृद्धिं कुरु कुरु सकलसौख्यं सौभाग्यं कुरु कुरु श्री श्रीं श्रीं वो ॐ श्रीं ह्रीं श्रीं चिन्तामणिगणपते वाञ्छितार्धं पूरय पूरय लक्ष्मीदायकार्धं वृद्धिं कुरु कुरु सकलसौख्यं सौभाग्यं कुरु कुरु श्री ह्रीं श्री श्री ह्रीं चिंतामणिगणपते वंचिता पूरय पूरय लक्ष्मीदायका वृद्धि कुरु कुकल सौख्यम सौभाग्य कुरु कुरु श्री ह्री श्री ओंतामणिगणपत वंचिता पूरय पूरय लक्ष्मीद अर्धि कुर कुरु सकलसौख्यम सौभाग्यंरु ह्रें ह्रीं श्रेम ह्रीं श्री चिंतमणिगणपत वाकिता पूरय पूरय लक्ष्मीदायक अर्धम वृद्धि कुर कुरु सकलसौख्यम सौभाग्युर कुरु श्री ह्री श्रींू श्रीं रें श्रीं चिंतामणि गणपतये वांछितार्धं पूरय पूरय लक्ष्मी दायक अर्धं वरुद्धिं कुरु कुरु सकल सौख्यं सौभाग्यं कुरु कुरु श्रीं क्रीं श्रीं ओम ओम श्रीं रेम श्रीं चिंतामणि गणपतये वांछितार्थं पूरय पूरय लक्ष्मीदायकं अर्धम वृद्धिं कुरु कुरु, कुरु सकल सौख्यम सौभाग्यम कुरु कुरु, कुरु श्रीं रेम श्रीं

ो ह्री श्री चिंतामणिगणपत वाचिताधरय पूरय लक्ष्मीदायक अर्धि कुर कुरु सकल सौख्यम सौभाग्यु श्री ह्री श्री ओ श्रीं ह्रीं श्रीं चिंतामणिगणपत वंछिताधम पूरय पूरय लक्ष्मीदयक अर्धम वृद्धि कुर कु कुरु कुरु श्रीम ह्रीं श्रीम भो श्रीम चिंतामणि श्री चिंतामणिगणपत पूरय पूरय पोरय लक्ष्मीदायकर्धम वृद्धि कुरु सकल सकलसौख्यम सौभाग्यम कुरु श्रीम ह्री श्रीम भो श्रीम श्रीं श्रीम चिंतामणि चिंतामणिगणपत वाचिताधम पूरय पूरय లక్ష్మీదాయక అర్థం వృద్ధిం అర్ధం సకల కలుకుకలసౌభా సౌఖ్యం సౌభాగ్యం శ్రీం హ్రీం శ్రీం ఓం ఓం శ్రీం హ్రీం శ్రీం చింతామణి చమణిగపత వాంఛితార్థం పూరయ పూరయ లక్ష్మీదాయక అర్ధం వృద్ధిం సకల సౌఖ్యం సౌభాగ్యం కలు హ్రీం హ్రీం శ్రీం ఓం ॐ श्रीं ह्रीं श्रीं चिन्तामणि गणपतये वाितार्दं पूरय पूरय लक्ष्मीदायक अर्धं वृद्धिं कुरु कुरु सकलसौख्यं सौभाग्यं कुरु कुरु श्रीं ह्रीं श्रीं भो ॐ श्रीं ह्रीं श्रीं चिन्तामणि गणपतये वञ्चितार्दं पूरय पूरय लक्ष्मीदायक अर्धं वृद्धिं कुरु कुरु सकलसौख्यं सौभाग्यं कुरु कुरु ह्रीं ह्रीं श्रीं ॐ श्रीं ह्रीं श्रीं चिन्तामणिगणपतये वञ्चितार्दं पूरय पूरय लक्ष्मीदायक अर्धं वृद्धिं कुरु कुरु सकलसौख्यं सौभाग्यं कुरु कुरु ह्रीं ह्रीं श्रीं ॐ ॐ श्रीं ह्रीं श्रीं चिन्तामणिगणपतये वाञ्छितार्धं पूरय पूरय लक्ष्मीदायक अर्धं वृद्धिं कुरु कुरु सकलसौख्यं सौभाग्यं कुरु कुरु श्रीं ह्रीं श्रीं वो ॐ भ्रीं श्रीं चिन्तामणिगणपतये नमः ॐ नमो गणेशाय ॐ वीं चिन्तामणिचिन्तितः अर्धलाभपूरय पूरय लक्ष्मीयानयानय नमः स्वाहा ॐ श्रीं ह्रीं श्रीं चिन्तामणिगणपते वाञ्छितार्धं पूरय पूरय लक्ष्मीदायकार्धं वृद्धिं कुरु कुरु सकलसौख्यं सौभाग्यं कुरु कुरु श्रीं ह्रीं श्रीं ॐ श्रीगुरुभ्रोन्नवः ॐ श्रं ॐ जां ऐं ॐ श्रां धूं श्रं नं ॐ नमशिवायवेन्दत्रेय नमः ఓం శ్రీం హ్రీం క్లీం గ్లౌంగం గణపతయే నమో వరవరద సర్వజ్జన శమోనయ స్వాహ శుభం భూయోత్ చింతామణి గణపతి మహామంత్రం సంపూర్ణం ఈ మహామంత్రాన్ని సర్వకార్యసిద్ధికి సర్వకామ్య సిద్ధికి సిద్ధికి అన్ని కార్యాలు జయసిద్ధికోసరంగా దీన్ని విన్నట్టయితే ఉదయం మధ్యాహ్నం సాయంత్రం విన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది అని కపిల మహర్షి వాచ కాబట్టి ఈ యొక్క మంత్రాన్ని వింటూ ఉన్నట్టయితే అదే మననుకొచ్చేస్తుంది మననంకొచ్చిన తర్వాత అది హాయిగా మీ మనస్సులో నిలిచినప్పుడు ఆ గణపతిని మీరు ధ్యానించుకుంటూ చేసుకున్నట్టయితే సర్వకార్యసిద్ధి సర్వజయసిద్ధి గలుగుతుంది తథాస్తు శుభం లోకా లోకా భవంతు భవంతు సుఖినో భవంతు ఓం శాంతి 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 స్వస్తి